धिजो विप्रा विप्रस्य बृहतो विपश्चितः विहोत्रादधे बलिनामिदे गजन्महे देवस्य सवितुः परिष्कृतिः विजयवां ब्रह्मपूर्णं नमोभिर्विश्वोकायं निमत्स्येव सूराः शृण्वन्ति विश्वे अमृतस्य पुत्राः एतावानि दिव्यानि यस्य प्रयाणमन्वन्यगित्ययुर्देवा देवस्य महिमा नमच्चतः यः पार्थिवानि ममे सदेतशो रजागुंसदेवस्य विदामहित्वरा देव सवितः प्रसवयज्ञं प्रसवयज्ञपतिं भगागतिं योगं धर्मः वेदभोग्येतन्नः पुनादुवाचस्पतिर्वाचमज्ञस्वदाजनः अन्नो देव सवितर्दिव्यं प्रसवदेवादिभगुं सखिमिदगुं सप्राजितं धनजिदगुं सुवर्जितम् निजास्तमगुं समर्थयकाय रथं तरम् यज्ञायत्रवर्तने देवस्य सवितुः प्रसवेशिनोः बाहुभ्यां गोष्णोहस्ताभ्यां गायत्रेण छन्दसा जनेऽङ्गिरस्वरभृशनादिरसपृथिव्या सधस्थादग्निं पुरेष्टमङ्गिरस्वराभरत्रैष्टुभेन त्वा छन्दसा जनेऽङ्गिरस्वद्भृशनादिरसित्वया भुजगुं आग्निगुं सखेमखलितं पुरेष्यं जागतेन त्वा छन्दसा जनेऽङ्गिरस्वद्धस्ताधाय सविता बिभ्रतव्यगुं